विनिर्यतस्तव चरणाम्बुजद्वयाल् उदञ्जिदौ त्रिभुवनपावनौ रज महर्षय पुलगधरै कलेवरै उदु गिरे धृत तले पशून्विभा भवति समं कुमारगैः अघासुरा न्यरुणदघाय वर्तनीं भयानकः सपदि शयानकाकृतिः मघाचलप्रतिमतनोर्गुहानिभप्रसारित कानने मुखोदरं विहरणकौतुकाद्गता कुमारकाः किमपि विदूरगत्वयि प्रमाददः प्रविशति पन्नगोदरम् क्वथत्तनौ पशुपकुले स वात्सक त्वमपि विवेशित प्रभा सुहृज्जनं विशरणमाशुरक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डला विमोचयन् पशुपपशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्थमास्थितं महासुरप्रभवमहो महो, महा महो, महो महल् मिनर्गते त्वयि तु निलीनमञ्जसा नभस्थले ननुर्दुरथ जगुस्सुराः सविस्मयै कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामविमुरलीन् नितम्बके निवेशयन् कबलधर कराम्बुजे प्रहासयन् कलवचनैः कुमारगान् बुभोजिथ त्रिदशगणैर्मुदानुतः सुखाशनं विगतव गोपमण्डले मखाशनाल् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगल्पदे मरुल्पुरी निलय गदाल् प्रपाहि